श्रीगुरुभ्यो नमः। हरिः ॐ। प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रगुं हुवेम प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमधितेर्यो विधर्ता आद्रश्चिद्यं मन्यमानस्तुरश्चिद्राजा चिद्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्यराधो भगे मां धियमुदपतदन्नः भगप्रणोजनयगोभिरश्वैः भगप्रणभिर्नृवन्तस्यामा उतेदानीं भगवन्तस्यामोत प्रपित्व उत मध्ये अह्नाम् उदोदिता भगवन् सूर्यस्य वयं देवानागुं सुमतोस्यामा भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तस्यामा तन्त्वा भग सर्व इज्जो हवीमिसनो भगपुर एता भवेह समध्वरा योषसो नमं तदधिक्रावेव शुचये पदाय अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु अश्वावतीर्गोमतीर्न उषासो वीरवतीः सदमुच्छन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पातः स्वस्तिभिः सदा नः ॐ यो मा आग्ने भागिनगं सन्तमथा भागं चिकीर्षति अभागमग्ने तं कुरु मा भग्ने भागिनं कुरु भाग्यदेवतायै नमः। हरिः ॐ।